नमस्कारः मित्राणि। अद्य वयं वाल्मीकिरामायणतः एकं श्लोकं ज्ञातुं प्रयत्नं कुर्मः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। पुरा इक्ष्वाकुवंशे रामः नाम एकः सञ्जातः। सः सामान्यजनैः अपि श्रुतः आसीत्। सः नियतात्मा, स्वाधीन अन्तःकरणमनः, महावीर्यः, अधिकसामर्थ्यशाली, द्युतिमान् कान्तियुक्तः, धृतिमान् धैर्यसम्पन्नः, वशी जितेन्द्रियः आसीत्। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।